श्रीशिवशम्भुस्तोत्रम्। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिमलोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्वधबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरी प्रियमव्ययन्तं नमामि नित्यं क्षरमक्षरन्तं नमामि चिद्रूपमयेव भावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्वयातीतं नमामि तमपापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहूनि धत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तम विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिमलोक सदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरसन्ततन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुर अर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमस्त्रीत्रितयं य इच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारः सकलोपचारः सम्पूजितं सोममहं नमामि। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिमलोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्वधबीजरूपं नमामि विश्वस्थितिकारणं तं। नमामि संहारकरं नमामि। नमामि गौरी प्रियमव्ययन्तं नमामि नित्यं क्षरमक्षरन्तं। नमामि चिद्रूपमयेव भावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्वयातीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहूनि धत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिमलोक सदाशिवो यः। आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमे स्वरसन्ततन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुर अर्चितपादपद्मम्। नमामि देवी मुखवादनानाम् ईक्षार्थमस्त्रीत्रितयं य इच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः। अन्नप्रकारः सकलोपचारः सम्पूजितं सोममहं नमामि। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिमलोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्वधबीजरूपं। नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरी प्रियमव्ययन्तं नमामि नित्यं क्षरमक्षरन्तं। नमामि चिद्रूपमयेव भावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्वयातीतं नमामि तमपापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहूनि धत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तम विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिमलोक सदाशिवो यः। आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरसन्ततन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुर अर्चितपादपद्मम्। नमामि देवी मुखवादनानाम् ईक्षार्थमस्त्रीत्रितयं य ईच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः। अन्नप्रकारः सकलोपचारः सम्पूजितमसो ममहं नमामि। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्वधबीजरूपं। नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरी प्रियमव्ययन्तं नमामि नित्यं शरमक्षरं तं। नमामि चिद्रूपमयेव भावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्वयातीतं नमामि तमपापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहूनि धत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तम विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिमलोक सदाशिवो यः। आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरसन्ततन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनमचन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुर अर्चितपादपद्मं। नमामि देवी मुखवादनानां ईक्षार्थमस्त्रीत्रितयं य ईच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः। अन्नप्रकारः सकलोपचारः सम्पूजितमसो ममहं नमामि। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिमलोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्वधबीजरूपं। नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरी प्रियमव्ययन्तं नमामि नित्यं शरमक्षरन्तं। नमामि चिद्रूपमयेव भावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्वयातीतं नमामि तमपापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहूनि धत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तम विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिमलोकसदाशिवो यः। आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमे स्वरसन्ततन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनमचन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुर अर्चितपादपद्मं। नमामि देवी मुखवादनानां ईक्षार्थमस्त्रीत्रितयं य ईच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च विविधैश्च मन्त्रैः। अन्नप्रकारः सकलोपचारः सम्पूजितमसो ममहं नमामि। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिमलोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्वधबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरी प्रियमव्ययन्तं नमामि नित्यं शरमक्षरं तं नमामि चिद्रूपमयेव भावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्वयातीतं नमामि तमपापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहूनि धत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तम विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिमलोक सदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमे स्वरसन्ततन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुर अर्चितपादपद्मं नमामि देवी मुखवादनानां ईक्षार्थमस्त्रीत्रितयं य ईच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः। अन्नप्रकारः सकलोपचारः सम्पूजितमसो ममहं नमामि। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिमलोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्वधबीजरूपं। नमामि विश्वस्थितिकारणं तं। नमामि संहारकरं नमामि। नमामि गौरी प्रियमव्ययन्तं। नमामि नित्यं क्षरमक्षरन्तं। नमामि चिद्रूपमयेव भावं। त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां। नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं। नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्वयातीतं। नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं। नमामि रूपापि बहूनि धत्ते। यो विश्वगोप्ता सदसत्प्रणेता। नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं। तथा गतिमलोक सदाशिवो यः। आराधितो यश्च ददाति सर्वं। नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरसन्ततन्त्रं। उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं। पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं। उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुर अर्चितपादपद्मं। नमामि देवी मुखवादनानां। ईक्षार्थमस्त्रीत्रितयं य ईच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः। अन्नप्रकारः सकलोपचारः सम्पूजितमसो ममहं नमामि। नमामि शम्भुं पुरुषं पुराणं। नमामि सर्वज्ञमपारभावं। नमामि रुद्रं प्रभुमक्षयं तं। नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं। उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं। नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं। नमामि विश्वोद्वधबीजरूपं। नमामि विश्वस्थितिकारणं तं। नमामि संहारकरं नमामि। नमामि गौरी प्रियमव्ययन्तं। नमामि नित्यं क्षरमक्षरन्तं। नमामि चिद्रूपमयेव भावं। त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां। नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं। नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्वयातीतं। नमामि तमपापहरं नमामि। नमामि विश्वस्य हिते रतं तं। नमामि रूपापि बहूनि धत्ते। यो विश्वगोप्ता सदसत्प्रणेता। नमामि तम विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिमलोक सदाशिवो यः। आराधितो यश्च ददाति सर्वं। नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरसन्ततन्त्रम्। उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं। पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यं। उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुर अर्चितपादपद्मं। नमामि देवी मुखवादनानां। ईक्षार्थमस्त्रीत्रितयं य इच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः। अन्नप्रकारः सकलोपचारः सम्पूजितमसो ममहं नमामि। नमामि शम्भुं पुरुषं पुराणं। नमामि सर्वज्ञमपारभावं। नमामि रुद्रं प्रभुमक्षयं तं। नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं। उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं। नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं। नमामि विश्वोद्वधबीजरूपं। नमामि विश्वस्थितिकारणं तं। नमामि संहारकरं नमामि। नमामि गौरी प्रियमव्ययन्तं। नमामि नित्यं क्षरमक्षरं तं। नमामि चिद्रूपमयेव भावं। त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां। नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं। नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्वयातीतं। नमामि तमपापहरं नमामि। नमामि विश्वस्य हिते रतं तं। नमामि रूपापि बहूनि धत्ते। यो विश्वगोप्ता सदसत्प्रणेता। नमामि तम विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं। तथा गतिमलोक सदाशिवो यः। आराधितो यश्च ददाति सर्वं। नमामि दानप्रियमिष्टदेवं। नमामि सोमेश्वरसन्ततन्त्रम्। स्वरसन्ततन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुर अर्चितपादपद्मम्। नमामि देवी मुखवादनानाम् ईक्षार्थमस्त्रीत्रितयं य ईच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः। अन्नप्रकारः सकलोपचारः सम्पूजितमसो ममहं नमामि। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययन्तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्वधबीजरूपं। नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरी प्रियमव्ययन्तं नमामि नित्यं क्षरमक्षरं तं। नमामि चिद्रूपमयेव भावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयं करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्वयातीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहूनि धत्ते। यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिमलोकसदाशिवो यः। आराधितो यश्च ददाति सर्वं नमामि दानप्रियमिष्टदेवं। नमामि सोमे स्वरसन्ततन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादि सपुरन्दरादि सुरासुर अर्चितपादपद्मम्। नमामि देवी मुखवादनानाम् ईक्षार्थमस्त्रीत्रितयं य ईच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः। अन्नप्रकारः सकलोपचारः सम्पूजितमसो ममहं नमामि।